ॐ भ्रातरग्निं भ्रातरिन्द्रहं हवामहे भ्रातर्मित्रावरुणा भ्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रहं हुवेम प्रातर्जितं भगमुग्रहं हुवेम भयं पुत्रमदितेर्यो विधर्ता आद्रश्चिद्यं मन्यमानस्तुरश्चिद्राजा चिद्यं भगं भक्षेत्याह भगः प्रणेत भगसत्यराधो भगेमान्धियमुदपदन्नः भगः प्रणो जनय गोभिरश्वै भगः प्रणृभिर्नृवन्तः स्याम उतेदानीं भगवन्तः स्यामोत प्रपित्वहुतमध्ये अन्ना उतोदिता मघवन् सूर्यस्य भयं देवानागुं सुमतौ स्याम भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तः स्याम तन्त्वा भगः सर्वगिज्जो हवीमि स नो भगपुरगेता भवेह समध्वरायोषसो नमन्त दधिक्रावेव शुचये पदाय अर्वाचीनं वसुविधं भगन्नो रथमिवाश्वावाजिन आवहन्तु अश्वावतेर्गोमतेर्नवुषासो वीरवते सदमुच्यन्तु भद्राः कृतं दुहाना विश्वतः प्रवीणा यूयं पात स्वस्तिभिः सदा नः। यो मा आग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। ॐ शान्तिः शान्तिः शान्तिः।